करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदिः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदिः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदिः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदिः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमयसपर्या विघ्नविच्छेदहेतुर्जयति बटुकनाथः सिद्धिदिः साधकानाम्। करकलितकपालः कुण्डलीदण्डपाणिः तरुणतिमिरनीलव्यालयज्ञोपवीति
क्रतुसमय सपर्या विघ्न विच्छेद हेतुर् जयति बटुकनाथः सिद्धिदः साधकानाम्।